ज्योत्सनं चरो पूर्णपुत्र विनायकं भक्तावासं स्मरे नित्यं आयुकामार्थ सिद्धयेत। ॐ गणानां त्वा गणपतिगुं भवामहे, प्रियाणां त्वा प्रियपतिगुं भवामहे, निधिनां त्वा निधिपतिगुं भवामहे। वसो मम अहमजानि गणधमात्मजासि गणधम्बा। ॐ गणपतये नमः स्वाहा। प्रणम्यासि गौरीपुत्र विनायकं भक्तावासं स्मरे नित्यं आयुकामार्थ सिद्धयेत। ॐ गणपतये नमः स्वाहा। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं। ॐ गणपतये नमः स्वाहा। लंबोदरं पंचमं च षष्ठं विघ्नमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं। ॐ गणपतये नमः स्वाहा। नवमं बालचन्द्रं च दशमं तु विनायकं एकादशं गणपतिं द्वादशं तु गजाननं। ॐ गणपतये नमः स्वाहा। द्वादशैतानि नामानि त्रिसत्यं यावदेन्द्र न च विघ्नभयं तस्य सर्वसिद्धिकरं परम्। ॐ गणपतये नमः स्वाहा। विद्यार्थी लभते विद्यां, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रान्, मोक्षार्थी लभते गतिम्। ॐ गणपतये नमः स्वाहा। जपेत् गणपति स्तोत्रं सर्वमासे फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशय। ॐ गणपतये नमः स्वाहा। अष्टेभ्यो ब्राह्मणेभ्यः लिखित्वा समर्पयेत् तस्या विद्या भवेत् तस्या गणे तस्या प्रसादता। ॐ गणपतये नमः स्वाहा। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् स्वाहा। हस्ते जलमादाय कृतेन अनेन गणपतिर्देवता होमेन प्रियतां नमः सत्या सन्तु यजमानस्य अभिष्टकामा पूर्णा सन्तु मनोरथा। भगवती अम्बा का स्तवन कर ले, हाथ जोड़ ले जी। ओम या श्री स्वयं सुकृतिनां भवनेश्वर स्वाहा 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 स्वाहा। देवस्ता सविता मुलामुवसोः पवित्रेण सद्धारेण सुवाकामरुद्रः स्वाहा। ॐ भूर्भुवः स्वः भगवते मात्रायुगं विमलगृहे कश्यपत्राय कोणेनात्रायुगं सूर्येणाभिसृप्य। ॐ अग्नये हासकताराय अस्मिन् विश्वानि देववाय विद्वानि।